ओम ह्रीङ्कारासनगर्भिणां नलसिकां सौक्लीं कलां बिभ्रतीं सौवर्णां वरदारिणीं वरसुतां धौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकवासमङ्कुशधरं शक्रोजितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीं ॐ भूर्भुवस्वः श्री वासवी कन्यका परमेश्वरीमावाहयामि। ॐ अभयं करमावाहयामि। तदङ्गत्वेन प्राणप्रतिष्ठाके क्रियाके कर्मणि ॐ असुनेऽमृतमापः प्राणानेव यदास्थानमुपह्वयते। श्री सकल मंडपाधिष्ठान देवताभ्यो नमः नमः। वरदो भव, सुमुखो भव, सुप्रसन्नो भव, स्थिरासनं कुरु। अवृष्टेन बाह्य चक्रेण केतवे नमो नमः। ह्रीङ्काराधन गर्भिणां नलदिकां रौक्लीं कलां सौवर्ण संचारिणीं सिन्धूरारुण विग्रहां प्रणीयनां माणिक्य मौलिस्फुरदोतानायकशेखरास्मृति महादेव विश्वासः पाणिभ्यां मणिवर्णरत्नशिरामृतोत्पलं बिभ्रते सौम्यां भक्तकरस्परतिकरुणां ध्यायेत् परामाम्बिकां यागुं देन्दुषारहारदायासुप्रवस्त्रावतायामेनावरदण्डमण्डितकरा यास्वेन पद्मासना या ब्रह्माच्युत शङ्कर प्रभुतिर्देवैषदा वन्दिता सामां पादसरस्वती भगवती निःशेष जाड्यावह आवाहित सकल मंडपाधिष्ठान देवताभ्यो नमो नमः। ध्यायामि, ध्यान समर्पयामि, आवाहयामि, आसनं समर्पयामि, सुवर्ण नवरत्न खचित सिंहासनं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, पादयोः पाद्यं समर्पयामि, मुखे शुद्धाचमनीयं समर्पयामि। तदङ्गत्वेन ओम आपोष्टामयोपभास्तानवोर्च्छेददातनामहेरणाय चक्षुषे यो वश्यपदमोर्जहरस्य वाजेतेन औषधीर्माद्रः शुद्धोदकः स्नानं समर्पयामि। वस्त्रार्थे यज्ञोपवीतार्थे अक्षतान् समर्पयामि। अमीवो गन्धाः सुगन्धाः इमे अक्षताः सुवर्णाक्षताः इमानि पुष्पाणि सुपुष्पाणि सकलाराधनैः शिवपरमस्तु। गन्धद्वारान्तरादृशान्त्यपुष्टान्तरीशनीम् ईश्वर हरिद्रञ्जमयानीदं देवी कल्याणदाय कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया महादेवाभ्यं दास्यामि सुन्दरा। आयने परायणे दूर्वारोहं पुष्पिणे सदाच पुण्डरीकणसप्त गुहायि मे। श्री महामण्डपाधिष्ठान देवताभ्यो नमो नमः। सकलदिवां योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद ఆయతనవాన్ భవతి। నమః అన్నప్పుడల్లా కూడా ఒక్కొక్క పుష్పాన్ని అక్కడ కలశం దగ్గర వేస్తా ఉండండి। ఓం సరస్వత్యై నమః, ఓం మహాభద్రాయై నమః, ఓం మహామాయాయ నమః, వరప్రదాయ నమః, శ్రీమతయై నమః, ఓం పద్మనిలయాయ నమః, పద్మాక్షే నమః, పద్మోక్త్రాయ నమః, ఓం రమాయై నమః, వరాయై నమః, కామరూపాయ నమః, ఓం మహావిద్యాయై నమః, ఓం మహాపాదకనాశన్యై నమః, ఓం మహాశ్రయాయై నమః, ఓం మహామాలిన్యై నమః, ఓం మహాభోగాయై నమః, ఓం మహాభుజాయ నమః, ఓం మహాభాగాయ నమః, ఓం మహోత్సాహాయ నమః, ఓం దివ్యాంగాయ నమః, ఓం గురవందితాయ నమః, ఓం మహాకాళ్యై నమః, ఓం మహాభాషాయై నమః, ఓం మహాకారాయై నమః, ఓం మహాంకుశాయై నమః, ఓం పీతాయై నమః, ఓం నిర్మలాయై నమః, ఓం విశ్వాయై నమః, ఓం విద్యుత్మాలాయై నమః, ఓం వైష్ణవ్యై నమః, ఓం చంద్రకాయై నమః, ఓం చంద్రవదనాయై నమః, ఓం చంద్రలేఖ విభూషితాయై నమః, ఓం సావిత్ర్యై నమః, ఓం విద్యావాసాయై నమః, విద్యాజలజల విరాజితాయై నమః, ఓం చండికాయై నమః, ఓం వైష్ణవ్యై నమః, ఓం బ్రాహ్మ్యై నమః, ఓం బ్రహ్మజ్ఞానైక సాధనాయ నమః, ఓం సౌదామిన్యై నమః, ఓం సుధామూర్త్యై నమః, సుభద్రాయై నమః, సురపూజితాయ నమః, సువాసిన్యై నమః, ఓం సునాదాయై నమః, ఓం వినీత్రాయై నమః, ఓం పద్మలోచనాయై నమః, ఓం విద్యారూపాయై నమః, ఓం విశాలాక్ష్యై నమః, ఓం బ్రహ్మజాయాయై నమః, ఓం మహాబలాయై నమః, ఓం త్రయీమూర్త్యై నమః, ఓం త్రికాలాజ్ఞాయై నమః, ఓం త్రిగుణాయై నమః, ఓం శాస్త్రరూపిణ్యై నమః, శుభ శుంభార మదిన్యై నమః, శుభదాయై నమః, సర్వాత్మ స్వరాత్మకాయై నమః, ఓం రక్తబీజ నియంత్రయై నమః, చాముండాయై నమః, అంబికాయై నమః, ముండకాయ ప్రహరణాయ నమః, ధూమ్రలోచనమర్ధనాయై నమః, సర్వదేవస్తుతాయై నమః, సౌమ్యాయ నమః, సురాసుర నమస్కృతాయై నమః, కాళరాత్ర్యై నమః, కాలాధరాయై నమః, రూపసౌభాగ్యదాయిన్యై నమః, వాగ్దేవ్యై నమః, వరారోహాయై నమః, వారాహ్యై నమః, వారిజాసనాయై నమః, చిత్రాంబరాయై నమః, చిత్రగంధాయై నమః, చిత్రమాల్యావిభూషితాయై నమః, కాంతాయై నమః, కామామృతాయై నమః, వంద్యాయై నమః, విద్యాధర సుపూజితాయై నమః, శ్వేతాననాయై నమః, నీలాభుజాయై నమః।